is Swayam Swarup Sahu. I study in class 6B and my school name is Chlorophyll School, Brahmapur. अथ यति पंचकम् वेदान्तवाक्येषु सदा रमन्तो भिक्षानन्मात्रेण चतुष्टिमन्तः अशोकमन्तः करणे चरन्तः कोऽपि नवन्तः खलु भाग्यवन्तः मूलं तरो केवलमाश्रयन्तः पाणिद्वयं भोक्तुममन्त्रयन्तः कन्थामिव श्रीमपि कुत्सयन्तः कोऽपि नवन्तः खलु भाग्यवन्तः स्वानन्दभावे परितुष्टिमन्तः सुशान्त सर्वेन्द्रियवृत्तिमन्तः अहर्निशं ब्रह्मसुखे रमन्तः कोऽपि नवन्तः खलु भाग्यवन्तः देहाधिभावं परिवर्तयन्तः आत्मानमात्मान्यवलोकयन्तः नान्तं न मध्यं न बहिः स्मरन्तः कोऽपि नवन्तः खलु भाग्यवन्तः ब्रह्माक्षरं पावनमुच्चरन्तो ब्रह्माहमस्मीति विभावयन्तः भिक्षाशिनो दिक्षु परिब्रह्मणन्तः कोऽपि नवन्तः खलु भाग्यवन्तः